శ్రీ గురుభ్యో నమః. శ్రీ విష్ణు సహస్రనామ స్తోత్రంలోని పూర్వపీఠిక నేర్చుకుందాం. ఓం శుక్లాంబరధరం శుక్లాంబరధరం విష్ణుం విష్ణుం శశివర్ణం శశివర్ణం చతుర్భుజం చతుర్భుజం ప్రసన్నవదనం ప్రసన్నవదనం ధ్యాయేత్ ధ్యాయేత్ సర్వ సర్వ విఘ్నోపశాంతయే విఘ్నోపశాంతయే. శుక్లాంబరధరం విష్ణుం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే సర్వవిఘ్నోపశాంతయే. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్య యస్య విరద విరద వక్త్రాద్యా వక్త్రాద్యా పారిషద్యా పారిషద్యా పరస్సతం పరస్సతం విఘ్నం విఘ్నం నిఘ్నంతి నిఘ్నంతి సతతం సతతం విష్వక్సేనం విష్వక్సేనం తమాశ్రయే తమాశ్రయే. యస్య యస్య విరద విరద వక్త్రాద్యాః వక్త్రాద్యాః పారిషద్యాః పారిషద్యాః పరస్సతం పరస్సతం విఘ్నం విఘ్నం నిఘ్నంతి నిఘ్నంతి సతతం సతతం విష్వక్సేనం విష్వక్సేనం తమాశ్రయే తమాశ్రయే. యస్య ద్విరదవక్త్రాద్యాః యస్య ద్విరదవక్త్రాద్యాః పారిషద్యాः పరస్సతం పారిషద్యాః పరస్సతం విఘ్నం నిఘ్నంతి సతతం విఘ్నం నిఘ్నంతి సతతం విష్వక్సేనం తమాశ్రయే విష్వక్సేనం తమాశ్రయే. యస్య ద్విరదవక్త్రాద్యాః యస్య ద్విరదవక్త్రాద్యాః పారిషద్యాः పరస్సతం పారిషద్యాః పరస్సతం విఘ్నం నిఘ్నంతి సతతం విఘ్నం నిఘ్నంతి సతతం విష్వక్సేనం తమాశ్రయే విష్వక్సేనం తమాశ్రయే. యస్య ద్విరదవక్త్రాద్యాः పారిషద్యాः పరస్సతం యస్య ద్విరదవక్త్రాద్యాः పారిషద్యాः పరస్సతం విఘ్నం నిఘ్నంతి సతతం విష్వక్సేనం తమాశ్రయే విఘ్నం నిఘ్నంతి సతతం విష్వక్సేనం తమాశ్రయే. మూడవ శ్లోకం. వ్యాసం వ్యాసం వసిష్ఠనప్తారం వసిష్ఠనప్తారం శక్తేః శక్తేః పౌత్రమకల్మషం పౌత్రమకల్మషం పరాశరాత్మజం పరాశరాత్మజం వందే వందే సుకతాతం సుకతాతం తపోనిధిం తపోనిధిం వ్యాసం వ్యాసం వసిష్ఠనప్తారం. वसिष्ठनप्तारं वसिष्ठनप्तारं शक्तेः शक्तेः पौत्रमकल्मषम् पौत्रमकल्मषम् पराशरात्मजम् पराशरात्मजम् वन्दे वन्दे सुकतातं सुकतातं तपोनिधिं तपोनिधिम् व्यासं वसिष्ठनप्तारं व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे पराशरात्मजं वन्दे सुकतातं तपोनिधिं सुकतातं तपोनिधिम् व्यासं वसिष्ठनप्तारं व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे पराशरात्मजं वन्दे सुकतातं तपोनिधिं सुकतातं तपोनिधिम् सुकतातं तपोनिधिं सुकतातं तपोनिधिम् व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे सुकतातं तपोनिधिम् पराशरात्मजं वन्दे सुकतातं तपोनिधिम् व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे सुकतातं तपोनिधिम् पराशरात्मजं वन्दे सुकतातं तपोनिधिम् व्यासाय व्यासाय विष्णुरूपाय विष्णुरूपाय व्यासरूपाय व्यासरूपाय विष्णवे विष्णवे नमो नमो वै वै ब्रह्मनिधये ब्रह्मनिधये वासिष्ठाय वासिष्ठाय नमो नमः नमो नमः। व्यासाय व्यासाय विष्णुरूपाय विष्णुरूपाय व्यासरूपाय व्यासरूपाय विष्णवे विष्णवे नमो नमो वै वै ब्रह्मनिधये ब्रह्मनिधये वासिष्ठाय वासिष्ठाय नमो नमः नमो नमः। व्यासाय विष्णुरूपाय व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः वासिष्ठाय नमो नमः। व्यासाय विष्णुरूपाय व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये नमो वै ब्रह्मनिधये। वासिष्ठाय नमो नमः। वासिष्ठाय नमो नमः। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे। नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे। नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय अविकाराय शुद्धाय शुद्धाय नित्याय नित्याय परमात्मने परमात्मने सदैकरूप सदैकरूप रूपाय रूपाय विष्णवे विष्णवे सर्वजिष्णवे सर्वजिष्णवे। अविकाराय अविकाराय शुद्धाय शुद्धाय नित्याय नित्याय परमात्मने परमात्मने सदैकरूप सदैकरूप रूपाय रूपाय विष्णवे विष्णवे सर्वजिष्णवे सर्वजिष्णवे। अविकाराय शुद्धाय अविकाराय शुद्धाय नित्याय परमात्मने नित्याय परमात्मने सदैकरूपरूपाय सदैकरूपरूपाय विष्णवे सर्वजिष्णवे विष्णवे सर्वजिष्णवे। अविकाराय शुद्धाय अविकाराय शुद्धाय नित्याय परमात्मने नित्याय परमात्मने सदैकरूपरूपाय सदैकरूपरूपाय विष्णवे सर्वजिष्णवे विष्णवे सर्वजिष्णवे। अविकाराय शुद्धाय नित्याय परमात्मने अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। अविकाराय शुद्धाय नित्याय परमात्मने अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य यस्य स्मरण स्मरण मात्रेण मात्रेण जन्म संसार बन्धनात् बन्धनात् विमुच्यते विमुच्यते नमस्तस्मै नमस्तस्मै विष्णवे विष्णवे। प्रभविष्णवे। प्रभविष्णवे। यस्य। यस्य। स्मरण। स्मरण। मात्रेण। मात्रेण। जन्म। जन्म। संसार। संसार। बन्धनात्। बन्धनात्। विमुच्यते। विमुच्यते। नमस्तस्मै। नमस्तस्मै। विष्णवे। विष्णवे। प्रभविष्णवे। प्रभविष्णवे। यस्य स्मरणमात्रेण। यस्य स्मरणमात्रेण। यस्य स्मरणमात्रेण। यस्य स्मरणमात्रेण। जन्म संसारबन्धनात्। जन्म संसारबन्धनात्। विमुच्यते नमस्तस्मै। विमुच्यते नमस्तस्मै। विष्णवे प्रभविष्णवे। विष्णवे प्रभविष्णवे। यस्य स्मरणमात्रेण। यस्य स्मरणमात्रेण। जन्म संसारबन्धनात्। जन्म संसारबन्धनात्। विमुच्यते नमस्तस्मै। विमुच्यते नमस्तस्मै। विष्णवे प्रभविष्णवे। विष्णवे प्रभविष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात्। यस्य स्मरणमात्रेण जन्म संसारबन्धनात्। विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो। ॐ नमो। विष्णवे। विष्णवे। प्रभविष्णवे। प्रभविष्णवे। ॐ नमो। ॐ नमो। विष्णवे प्रभविष्णवे। विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे।